ॐ श्री गणेशाय नमः। ॐ श्री गुरुवे नमः। ॐ नमः शिवाय। श्री ललिता सहस्रनाम स्तोत्रम् नारद पुराणान्तर्गतम्। नारद पुराण अंतर्गते सकवच श्री ललिता सहस्रनाम स्तोत्रम्। ॐ ऐं ह्रीं श्रीं श्री ललितायै नमः। ॐ ऐं ह्रीं श्रीं श्री ललितायै नमः। ॐ ऐं ह्रीं श्रीं श्री ललितायै नमः। मूल नाम पाठ। ॐ ललिता चापि वा कामेश्वरी च भगमालिनी नित्यक्लिन्ना च भेरुण्डा कीर्तिता वह्निवासिनी वज्रेश्वरी तथा दूती त्वरिता कुलसुंदरी नित्या संवित् तथा नीलपताका विजया हव्वया सर्वमंगलिका चापि ज्वाला मालिनी संगीता चित्रा चेति क्रमान् नित्याः षोडशापीष्टविग्रहाः कुरुकुल्ला च वाराही द्वय एते चेष्टविग्रहे वशिनी चापि कामेशी मोहिनी विमलारुणा तपिनी च तथा सर्वेश्वरी चाप्यथ कौलिनी मुद्राणं तनुरीश्वर्णरूपा च अपार्णविग्रहा पाशवर्णशरीरा चाकुरवर्णसुवपुर्धरा त्रिखंडा अस्थापनी सन्निरोधनी चावगुण्ठनी सन्निधानेषु चापाख्या तथा पाशाङ्कुशाभिधा नमस्कृतिस्तथा संक्षोभणी विद्रावणी तथा आकर्षणी च विख्याता तथैवावेशकारिणी उन्मादिनी महापूर्वा कुशाथो खेचरी मता बीजाशक्तय उत्थापना च स्थूल सूक्ष्म पराभिधा अणिमा लघिमा चैव महिमा गरिमा तथा प्राप्तिः प्रकामिता चापि चेषिता च ईशिता वशिता तथा भुक्तिः सिद्धिस्तथैवेच्छा सिद्धिरूपा च कीर्तिता ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही इंद्राणी चामुंडा महालक्ष्मी स्वरूपिणी कामा बुद्धिरहंकार शब्द स्पर्श स्वरूपिणी रूपरूपा रसाहवाच गंधवित्त धृतिस्तथा नाभबीजा अमृताख्या च स्मृति देहात्मरूपिणी कुसुमा मेखला चापि मदना मदनातुरा रेखा संवेगिनी चैव हयंकुशा मालिनीति च रेखा संवेगिनी चैव हयंकुशा मालिनीति च संक्षोभिणी तथा विद्राविण्य आकर्षणरूपिणी आह्लादिनीति च प्रोक्ता तथा सम्मोहिनीति च अस्तंभिनी जंभिनी चैव वशंकर्यथ रंजिनी उन्मादिनी तथैवार्थ साधिनीति प्रकीर्तिता संपत्ति पूर्णा सा मंत्रमयी द्वंद्व क्षयंकरी सिद्धिः संपत् प्रदा चैव प्रियमंगलकारिणी काम प्रदा निगदिता तथा दुःख विमोचिनी। मृत्युप्रशमनी चैव तथा विघ्ननिवारिणी। अङ्गसुन्दरीका चैव तथा सौभाग्यदायिनी। ज्ञानैश्वर्यप्रदा ज्ञानमयी चैव च पञ्चमी। विन्ध्यवासन का घोरस्वरूपा पापहारिणी। तथानन्दमयी रक्षारूपेप्सितफलप्रदा। जयिनी विमला चाथ कामेशी वज्रिणी भगा। त्रैलोक्यमोहना अस्थाना सर्वाशा परिपूरणी। सर्वसंक्षोभणगता सौभाग्यप्रदसंस्थिता। सर्वार्थसाधकागारा सर्वरोगहरा स्थिता। सर्वरक्षाकरा अस्थाना सर्वसिद्धिप्रद स्थिता। सर्वानन्दमयाधार बिन्दुस्थान शिवात्मिका। प्रकृष्टा च तथा गुप्ता ज्ञेया गुप्ततरापि च। सम्प्रदाय स्वरूपा च कुलकौलनिगर्भगा। रहस्या परापर प्राकृत तथैवातिरहस्यका। त्रिपुरा त्रिपुरेशी च तथैव पुरवासिनी। श्रीमालिनी च सिद्धान्ता महात्रिपुरसुन्दरी। नवरत्नमयद्वीपनवखण्डविराजिता। कल्पकोद्यानसंस्था च ऋतुरूपेन्द्रियार्चका। कल्पक उद्यान संस्था च ऋतुरूप इंद्रिय अर्चका। अर्थ कालमुद्रा मातृकाख्या रत्नदेशोपदेशिका। तत्त्वाग्रहाभिधामूर्तिस्तथैव विषयद्वीपा। देशकालाकारशब्दरूपा सङ्गीतयोगिनी। समस्तगुप्तप्रकटसिद्धयोगिनी चक्रयुक्। वहनी सूर्येन्दुभूताह्वा तथात्मा अष्टाक्षराहवया। पञ्चधार्चा स्वरूपा च नानाव्रतसमाहवया। निषिद्ध आचाररहिता सिद्धचिह्नस्वरूपिणी। चतुर्धा कूर्मभागस्था नित्याद्यर्चा स्वरूपिणी। दमनादिसमभ्यर्चा षट्कर्मसिद्धिदायिनी। तिथिवार पृथग्द्रव्यसमर्चन शुभावहा। वायोष्य अनङ्गकुसुमा तथैव अनङ्गमेखला। अनङ्गमदना अनङ्गमदनातुरसाहवया। मददेगिनिका चैव तथा भुवनपालिनी। शशिलेखा समुद्दिष्टा गतिलेखा हव्वया मता। श्रद्धा प्रीतिरतिश्चैव धृतिः कान्तिर्मनोरमा। मनोहरा समाख्याता तथैव हि मनोरथा। मदनोन्मादिनी चैव मोदिनी शङ्खिनी तथा। शोषिनी चैव शङ्कारी सिञ्जिनी सुभगा तथा। पूषा चेद्वा सुमनसा रतिः प्रीतिर्धृतिस्तथा। ऋद्धिः सौम्या मरीचिश्च तथैव हय अंशुमालिनी। हय अंशुमालिनी शशिनी चाङ्गिरा छाया तथा सम्पूर्णमण्डला। तुष्टिस्तथा अमृताख्या च डाकिनी साथ लोकपा। बटुके भास्वरूपा च दुर्गा क्षेत्रेशरूपिणी। कामराजस्वरूपा च तथा मन्मथरूपिणी। कन्दर्परूपिणी चैव तथा मकरकेतना। मनोभवस्वरूपा च भारती वर्णरूपिणी। मदना मोहिनी लीला जम्भिनी चोद्यमा शुभा च उद्यमा शुभा हलादिनी द्राविणी प्रीतिरति रक्ता मनोरमा सर्वोन्मादा सर्वमुखा हय अभंगा चामितोद्यमा अनल्पा अव्यक्त विभवा विविधा अक्षोभ विग्रहा रागशक्तिर्द्वेषशक्तिस्तथा शब्दादिरूपिणी नित्या निरंजना क्लिन्ना क्लेदिनी मदनातुरा मदद्रवा द्राविणी च द्रविणी चेति कीर्तिता मदाविला मंगला च मन्मथानि मनस्विनी मोहा मोदा मानमयी माया मंदामितावती विजया विमला चैव शुभा विश्वा तथैव च विभूतिर्विनता चैव विविधा विनता क्रमात् कमला कामिनी चैव किराता कीर्तिरूपिणी कुट्टिनी च समुद्दिष्टा तथैव कुलसुन्दरी कल्याणी कालकोला च डाकिनी शाकिनी तथा लाकिनी काकिनी चैव राकिनी काकिनी तथा इच्छा ज्ञाना क्रियाख्या चाप्य आयुधाष्टकधारिणी कपर्दिनी समुद्दिष्टा तथैव कुलसुन्दरी ज्वालिनी विस्फुलिंगा च मंगला सुमनोहरा कनका किन्वा विद्या विविधा च प्रकीर्तिता मेषा वृषा हव्या चैव मिथुना कर्कटा तथा सिंहा कन्या तुला कीटा चापा च मकरा तथा कुंभा मीना च सारा च सर्वभक्षा तथैव च विश्वात्मा विविधोद्भूत चित्ररूपा च कीर्तिता निःसपत्ना निरातंका याचना अचिंत्य वैभवा रक्ता चैव ततः प्रोक्ता विद्या प्राप्ति स्वरूपिणी हृल्लेखा क्लेदिनी क्लिन्ना क्षोभिणी मदनातुरा निरंजना रागवती तथैव मदनावती मेखला द्राविणी वेगवती चैव प्रकीर्तिता कमला कामिनी कल्पा कला च कलिताद्भुता किराता च तथा काला कदना कौशिका तथा कम्बुवादनिका चैव कातरा कपटा तथा कीर्तिश्चापि कुमारी च कुंकुमा परिकीर्तिता भंजिनी वेगिनी नागा चपला पेशला सती रतिः श्रद्धा भोगलोला मदोन्मत्ता मनस्विनी विह्वला कर्षिणी लोला तथा मदन मालिनी विनोदा कौतुका पुण्या पुराणा परिकीर्तिता वागीशी वरदा विश्वा विभवा विघ्नकारिणी वागीशी वरदा विश्वा विभवा विघ्नकारिणी बीज विघ्न हरा विद्या सुमुखी सुंदरी तथा सारा च सुमना चैव तथा प्रोक्ता सरस्वती समया सर्वगा विद्धा शिवा वाणी च कीर्तिता दूर सिद्धा तथा प्रोक्ताथो विग्रहवती मता नादा मनोन्मनी प्राण प्रतिष्ठारुण वैभवा प्राणापाना समाना च व्यानो दाना च कीर्तिता नागा कूर्मा च क्रीकला देवदत्ता धनंजया फटकारी किंकराराध्या जया च विजया तथा। हुंकारी खेचरी चंडम छेदिनी छपीणी तथा स्त्री हुंकारी क्षेमकारी चतुरक्षर रूपिणी श्रीविद्या मतवर्णांगी काली याम्या निरीपार्णका। भाषा सरस्वती वाणी संस्कृता प्राकृता परा बहुरूपा चित्तरूपा रम्यानंदा च कौतुका त्रयाख्या परमात्माख्या आप्यमेय विभवा तथा वाक्स्वरूपा बिंदु सर्गरूपा विश्वात्मिका तथा त्रैपुरकन्दाख्या ज्ञात्रादि त्रिविधात्मिका आयुर्लक्ष्मी कीर्ति भोग सौंदर्य आरोग्यदायिका ऐहिक आमुष्मिक ज्ञानमयी च परिकीर्तिता जीवाख्या विजयाख्या च तथैव विश्वविन्मयी हृदादि विद्या रूपादि भानुरूपा जगद्वपुः विश्वमोहनिका चैव त्रिपुरा अमृतसंज्ञिका सर्व आप्यायन रूपा च मोहिनी क्षोभणी तथा क्लेदिनी च समाख्याता तथैव च महोदया संपत्करी हल क्षारणा सीमा मातृतनुरतिः प्रीतिर्मनोभवा वापि प्रोक्ता वाराधिपा तथा त्रिकूटा चापि षट्कूटा पंचकूटा विशुद्धगा अनाहत गता चैव मणिपूरक संस्थिता स्वाधिष्ठान समासीना आधारस्था आज्ञा समास्थिता 36 कूटरूपा च 50 मिथुनात्मिका पादुकादिक सिद्धिशा तथा विजयदायिनी कामरूप प्रदा वेताल रूपा च पिशाचिका विचित्रा विभ्रमा हंसी भीषणी जनरंजिका विचित्रा विभ्रमा हंसी भीषणी जनरंजिका विशाला मदना तुष्टा कालकंठी महाभया महाअभया दोनों हो सकता है। माहेन्द्री शंखिनी चैन्द्री च ऐन्द्री मंगला वटवासिनी मेखला सकला लक्ष्मीर्मालिनी विश्वनायिका सुलोचना सुशोभा च कामदा च विलासिनी कामेश्वरी नंदिनी च स्वर्णरेखा मनोहरा प्रमोदा रागिणी सिद्धा पद्मिनी च रतिप्रिया कल्याणदा कला दक्षा ततश्च सुरसुंदरी विभ्रमा वाहका वीरा विकला कोरका कविः सिंहनादा महानादा सुग्रीवा मर्कटा शठा विभ्रमा वाहका वीरा विकला कोरका कविः सिंहनादा महानादा सुग्रीवा मर्कटा शठा बिडालाक्षा बिडालास्या कुमारी खेचरी भवा मयूरा मंगला भीमा द्वीपवक्त्रा खरानना मातंगी च निशाचारा वृषग्राहा वृकानना सैरिभास्या गजमुखा पशुवक्त्रा मृगानना क्षोभका मणिभद्रा च क्रीडका सिंहचक्रका महोदरा स्थूलशिखा विकृतास्या वरानना चपला कुक्कुटास्या च पाविनी मदनालसा। मनोहरा दीर्घजङ्घा स्थूलदन्ता दशानना सुमुखा पण्डिता क्रुद्धा वराहास्या सटामुखा कपटा कौतुका काला किङ्करा कितवा खला भक्षका भयदा सिद्धा सर्वगा च प्रकीर्तिता जया च विजया दुर्गा भद्रा भद्रकरी तथा अंबिका वामदेवी च महामाया स्वरूपिणी विदारिका विश्वमयी विश्वा विश्वविभञ्जिता वीरा विक्षोभिणी विद्या विनोदा बीज विग्रहा वीतशोका विषग्रीवा विपुला विजयप्रदा विभवा विविधा विप्रा तथैव परिकीर्तिता मनोहरा मंगला च मदोत्सिक्ता मनस्विनी मानिनी मधुरा माया मोहिनी च तथा स्मृता भद्रा भवानी भव्या च विशालाक्षी शुचिस्मिता ककुभा कमला कल्पा कलाथो पूरणी तथा नित्या चाप्य अमृता चैव जीविता च तथा दया अशोका हय अमला पूर्णा पूर्णा भाग्योद्यता तथा पूर्णा भाग्योद्यता तथा विवेका विभवा विश्वावितता च प्रकीर्तिता कामिनी खेचरी गर्वा पुराणा परमेश्वरी गौरी शिवा हय अमेया च विमला विजया परा पवित्रा पद्मिनी विद्या विश्वेशी शिववल्लभा अशेषरूपा हय आनंदा अंबुजाक्षी चाप्य अनिंदिता वरदा वाक्यदा वाणी विविधा वेद विग्रहा विद्या वागीश्वरी सत्या संयता च सरस्वती निर्मलानंदरूपा च हय अमृता मानदा तथा पूषा चैव तथा पुष्टिस्तुष्टिश्चापि रतिर्धृतिः पूषा चैव तथा पुष्टिस्तुष्टिश्चापि रतिर्धृतिः शशिनी चंद्रिका कान्तिर्ज्योत्सना श्रीः प्रीतिरंगदा पूर्णा पूर्णामृता कामदायिनी इंदुकलात्मिका तपिनी तापिनी धूम्रा मरीचिर्ज्वालिनी रुचिः सुषुम्ना भोगदा विश्वाबाधिनी धारिणी क्षमा धूम्रार्चिर्उष्मा ज्वलिनी ज्वालिनी विस्फुलिंगिनी सुश्रीः स्वरूपा कपिला हव्य कव्यवहा तथा घस्मरा विश्वकवला लोलाक्षी लोलजिह्विका सर्वभक्षा सहस्राक्षी निःसंगा च गतिप्रिया अचिन्तया चाप्रमेया च अप्रमेया च पूर्णरूपा दुरासदा सर्वा संसिद्धिरूपा च पावनित्यैकरूपिणी तथा यामलवेदाख्या शाक्ते वेदस्वरूपिणी तथा शाम्भववेधा च भावना सिद्धिसूचिनी वहनी रूपा तथा दस्रा हय अमा विघ्ना भुजंगमा हय अमा अविघ्ना भुजंगमा दोनों हो सकता है। षण्मुखा रवि रूपा च माता दुर्गा दिशा तथा धनदा केशवा चापि यमी चैव हरा शशा अश्विनी च यमी वहनी रूपा धात्रीति कीर्तिता चंद्रा शिवादितिर्जीवा चंद्रा शिवा अदितिर्जीवा। सर्पिणी पितृरूपिणी अर्यम्मना च भगा सूर्या त्वाष्ट्री मारुति संज्ञिका इन्द्राग्निरूपा मित्रा चापि इन्द्राणी निरृतिर्जला वैश्वदेवी हरित भूर्वासवी वरुणा जया अहिर्बुधन्या पूषणी च तथा कारस्करा उदुम्बरा जम्बुका च खदीरा कृष्णरूपिणी वंशा च पिप्पला नागा रोहिणा च पलाशका पक्षका च तथा अम्बष्ठा बिल्वा चार्जुन च अर्जुनरूपिणी विकङ्कता च ककुभा सरला चापि सर्जिका बंजुला पनसारका च शमीहली प्रियाम्रका निम्बा मधुक संज्ञा चाप्य अश्वत्था च गजाहव्या नागिनी सर्पिणी चैव शुनी चापि बिडालिकी छागी मार्जारिका मूषी वृषभा माहिषी तथा शार्दूली सैर्भी व्याघ्री हरिणी च मृगी शुनी कपिरूपा च गोघण्टा वानरी च नराश्विनी नगा गौरहस्तिनी चेति तथा षट् चक्रवासिनी त्रिखंडा तीरपालाख्या ब्राह्मणी द्रविणी तथा सोमा सूर्या तिथिर्वारा योगार्छा कारणात्मिका यक्षिणी तारणा व्योम शब्दाद्या प्राणिनी च धीः क्रोधिनी स्तंभिनी चंडोच चंडा ब्राह्म्यादिरूपिणी सिंह अस्था व्याघ्रगा चैव गजाश्वगरुड स्थिता भौमाप्या तेजसी वायुरूपिणी नाभसा तथा एकवक्त्रा चतुर्वक्त्रा नववक्त्रा कलानना पंचविंशतिवक्त्रा च षड्विंशद्वदना तथा 49 आस्या च चतुष्षष्टिमुखा तथा 49 आस्या च चतुष्षष्टिमुखा तथा 81 मुखा चैव शतानन समन्विता स्थूलरूपा सूक्ष्मरूपा तेजो विग्रहधारिणी वृणावृत्ति स्वरूपा च नाथावृत्ति स्वरूपिणी तत्त्वावृत्ति स्वरूपापि नित्यावृत्ति वपुर्धरा अंगावृत्ति स्वरूपा चाप्यायुधावृत्ति रूपिणी गुरुपंक्ति स्वरूपा च विद्यावृत्ति तनुस्तथा ब्रह्माद्यावृत्ति रूपा च परापश्यन्तिका तथा मध्यमा वैखरी शीर्ष कण्ठताल्वोष्ठदन्तगा जिह्वा मूलगता नासागतोरः स्थलगामिनी पदवाक्यस्वरूपा च वेदभाषा स्वरूपिणी सेकाख्या वीक्षणाख्या चोपदेशाख्या तथैव च व्याकुलाक्षरसंकेता गायत्री प्रणवादिका जप होमार्चन ध्यान यंत्र तर्पण रूपिणी सिद्ध सारस्वता मृत्युंजया च त्रिपुरा तथा गारुडा च अन्नपूर्णा चाप्य अश्वारूढ़ा नवात्मिका गौरी च देवी हृदया लक्षदा च मतंगिनी निष्कत्रयपदा चेष्टावादिनी च प्रकीर्तिता राजलक्ष्मीर्महालक्ष्मीः सिद्धलक्ष्मीर्गवानना राजलक्ष्मीर्महालक्ष्मीः सिद्धलक्ष्मीर्गवानना। ओम। माता का मूल सहस्रनाम यहीं तक है। इसके बाद फल श्रुति का भाग प्रारंभ हो जाता है, जो वीडियो के प्रथम भाग में रखा गया है। तो इस सहस्रनाम से संबंधित कुछ अन्य आवश्यक और गुप्त जानकारी के लिए वीडियो का प्रथम भाग भी आप अवश्य ही देखें। धन्यवाद।